हितोपदेश विषयके अस्मिन् नूतने पाठ्यक्रमे भवतां स्वागतं वर्तते। भवन्तः जानन्ति यदस्माकं कथापरम्परायां काचित् नीतिकथानां परम्परा वर्तते। तादृशकथानां प्रतिपादकः अन्यतमः ग्रन्थोऽयं वर्तते हितोपदेशः। तत्रैव प्रतिपादितानां कासाञ्चित् कथानाम् अध्ययनं वयम् अत्र करिष्यामः। तत्र पठनीयाः विषयाः सन्ति नीतिकथानाम् उद्भवः विकासश्च, पुनः लोककथाः, पुनः कथासाहित्यस्य उद्गमः, पंचतन्त्रस्य परिचयमपि वयम् अस्मिन् क्रमे पठिष्यामः। यतोहि हितोपदेशग्रन्थः यः वर्तते तस्य उपजीव्यग्रन्थः वर्तते पंचतन्त्रम्। अत्र पंचतन्त्रस्यापि परिचयं वयं प्राप्स्यामः। तदनन्तरं पंचतन्त्रस्य विषयवस्तु अस्ति, तत्रापि दृष्टिपातं करिष्यामः। तदनन्तरं हितोपदेशस्य परिचयं, तस्य वैशिष्ट्यं च वयं पठिष्यामः। आदौ अस्मिन् पाठे वयं कथानाम् उद्भवविकासादिविषये पठिष्यामः। भवन्तः जानन्ति यत् वयं सर्वेपि शैशवकाले पितामहीमुखात्, मातामहीमुखात्, मातुः मुखाद् वा कस्यचित् राज्ञः, कस्याश्चित् राजकुमार्याः, कस्यचित् पशुविशेषस्य वा कथाः श्रुताः। अतः वयं जानीमः यत् कथायाम् अतीव सरसं काव्यवस्तु भवति। इदं कथासाहित्यं बहुविधं वर्तते। तस्य संक्षेपेण परिचयम् आदौ वयं प्राप्नुमः। तत्र कथासाहित्यस्य विश्वसाहित्ये स्पृहणीयं स्थानं वर्तते इत्यपि अस्माभिः ज्ञायते एव। इदमपि विद्वांसः वदन्ति यत् भारतीयं यत् कथासाहित्यं वर्तते तदेव वस्तुतः विश्वकथासाहित्यस्य जनकं वर्तते। भारतीयकथासाहित्येनैव प्रेरणां प्राप्य अन्ये अपि विश्वस्य अन्ये ये कवयः महाकवयः अभूवन् ते कथानां लेखने प्रवृत्ताः अभवन् इत्यपि साहित्यस्य ऐतिह्यविदः वदन्ति। कथासाहित्यस्य सारल्यं, माधुर्यं, भावाभिव्यक्तिः, उपदेशप्रकारश्च श्रोतुः मनसि अपूर्वमेव आनन्दं जनयति। कथासाहित्ये पशवः, पक्षिणः, अन्ये च जीवाः मानवजीवनस्य प्रतीकभूताः दृश्यन्ते। पशुपक्षिणां माध्यमेन, तेषां चरितमाध्यमेन अत्र कवयः मनुष्याणां कृते शिक्षां प्रस्तुवन्ति। वस्तुतः सिंहः, शृगालः, मयूरः, मूषकः, काकः, कच्छपः, अन्ये च ये जीवाः सन्ति ते अत्र नीतिशिक्षाप्रदत्वेन चित्रिताः भवन्ति। अत्र अर्थात् नीतिकथासु। कथायां क्वचित् विनोदः भवति, क्वचित् हासः भवति, क्वचित् उल्लासः भवति, क्वचित् च छलविश्वासघातादयोऽपि भवन्ति। इदं कथासाहित्यं तावत् प्राचीनं वर्तते यावत् प्राचीनं पृथिव्यां मानवस्य अवतरणं विद्यते। अत्र भावानां सौन्दर्यस्य, वर्णविषयस्य वैविध्यं च विविध रुचिमतां मनुष्याणां मनो हरन्ति। वस्तुतः कथामाध्यमेन शिक्षायाः यः प्रकारः वर्तते सः अस्माकं पंचतन्त्रात् अथवा हितोपदेशात् यस्य हि अंशः वर्तते मित्रलाभः। यो हि मित्रलाभः भवतां पाठ्यक्रमे वर्तते तत्रापि प्रतिपादितं वर्तते। पुनः इदं कथासाहित्यं यदस्ति तद् वस्तुतः मुख्यरूपेण चतुर्धा विभज्यते। तत्र प्रथमः विभागः वर्तते अद्भुतकथानाम्। अस्माकं कथासाहित्ये काश्चन अद्भुतकथाः प्राप्यन्ते। यथा सिंहासनद्वादंशिका वर्तते, तादृशग्रन्थेषु अद्भुतकथाः सन्ति। पुत्तलिकानां कथाः सन्ति, अद्भुतकथाः सन्ति तत्र प्रतिपादिताः। अनन्तरं लोककथाः अपि वर्तन्ते। तत्र बृहत्कथामञ्जरी, कथासरित्सागर प्रभृति ग्रन्थेषु लोककथानां प्रतिपादनम् अतीव बाहुल्येन उपलभ्यते। अतः विद्वांसः लोककथामपि कथायाः विभागत्वेन अङ्गीकुर्वन्ति। अनन्तरं काश्चन भवन्ति कल्पितकथाः। तत्र कल्पनाप्रधानकथानां बाहुल्यं भवति। यथा कादम्बरी वर्तते। कादम्बर्यां राजा शूद्रकस्य वर्णनमस्ति, चाण्डालकन्यायाः वर्णनमस्ति, मुनेः हारीतस्य वर्णनमस्ति, महाश्वेतायाः वर्णनमस्ति, पुण्डरीकस्य वर्णनमस्ति, कपिञ्जलस्य वर्णनमस्ति,
चंद्रापीडादीनां तारापीडादीनां यद्वर्णनमस्ति तत्रवत् वस्तुतः ऐतिह्यं तत्र नास्ति तेषां अस्तित्वस्य। वस्तुतः तत् कविकल्पना प्राधान्येन तेषां काव्यपात्राणां चर्चा तत्र कृता वर्तते। तत्र अपूर्व एव रचना चातुरी कवीनां स्फुरति। अनन्तरं पशुकथाः चतुर्थः विभागः यः वर्तते सः विभागः पशुकथानां वर्तते। तत्र यथा पंचतंत्रमस्ति अस्माकं, पुनः हितोपदेशः यस्य अयं भागः मित्रलाभः वर्तते, मित्रलाभः अन्ये च तादृशाः ग्रन्थाः अस्मिन् वर्गे आयान्ति। तथापि व्यावहारिकरूपेण कथासाहित्यस्य द्वेधा विभागः कृतः वर्तते आचार्यैः। कथासाहित्यस्य यद्यपि चतुर्धा विभागः कृतः तथापि व्यावहारिकरूपेण द्वेधा विभागः आचार्यैः कृतः वर्तते। तत्र प्रथमः विभागः वर्तते नीतिकथानां। नीतिकथाः वस्तुतः बालोपयोगिन्यः भवन्ति। अत्र कथाछलेन बालानां कृते नीतिशिक्षा दीयते। जीवाः, जन्तवः, पशवः, पक्षिणश्च पात्ररूपेण एतादृशकथासु परिकल्प्यन्ते। नीतिकथा साहित्यं नीतिशास्त्रेण सम्बद्धं भवति। कथानां माध्यमेन अस्माकं नीतिशास्त्रस्य ये विषयाः सन्ति तेषां प्रतिपादनम् अत्र कवयः कुर्वन्ति। अत्र जीवनस्य व्यावहारिकपक्षाणाम् अथ च दैनन्दिनजीवनस्य समाजस्य कर्तव्योपदेशस्य च प्राधान्येन वर्णनं भवति। यथा पंचतंत्रे वर्तते, यथा च हितोपदेशे वर्तते, यथा च अन्येषु अपि ग्रन्थेषु वर्तते यत् जीवनस्य विविधसमस्यानां कथं तत्र उपादानं कृत्वा समस्यानाम् उपादानं कृत्वा ताभ्यः समस्याभ्यः रक्षणस्य उपायाः कथं कथं चित्रिताः सन्ति इति एतेषां ग्रन्थानाम् अध्ययनेन वयं ज्ञातुं शक्नुमः। अनन्तरं लोककथाः सन्ति। लोककथासु लोकविषयाणां माध्यमेन जीवनस्य विविधपक्षाणां निरूपणं क्रियते। अस्माभिः मातुः मुखात्, पितामही मुखात्, मातामह्याः वा मुखात् याः कथाः श्रुताः तत्रापि एतादृशाः विषयाः वर्णिताः भवन्ति। ताः कथाः अद्यापि अस्माभिः स्मर्यन्ते। अतः कथायाः सर्वत्र प्राधान्यं लोके दृश्यते। अन्ये ये महाकवयः सन्ति केचन, ते कथानां माध्यमेन नीतेः शिक्षां दातुम् उद्यताः अभवन्। यथा अस्माकं पंचतंत्रग्रन्थस्य विषयः वर्तते, यथा च अस्माकं हितोपदेशग्रन्थस्य विषयः वर्तते। तत्र वस्तुतः नीतिकथानामेव प्राधान्यम् अस्ति। इदानीं नीतिकथानाम् उद्भवः कदा जातः, कः सर्वप्रथमः नीतिकथासम्बद्धः ग्रन्थः वर्तते इत्यपि अस्माकं मनसि आयाति। वस्तुतः यदा परिशीलनं क्रियते तदा एवं प्राप्यते यत् नीतिकथानामपि उद्भवः वैदिककाले एव समभवत्। यद्यपि तदानीन्तनः कश्चनपि स्वतन्त्रः ग्रन्थः नीतिकथाविषयकः न लभ्यते, तथापि ऋग्वेदे यानि सूक्तानि सन्ति, ऋग्वेदे ये मंत्राः सन्ति अथवा ऋग्वेदे ये प्रसंगाः सन्ति तत्र अनेकानि सूक्तानि तादृशाः सन्ति यत्र कथासाहित्यस्य मुख्यं संवादतत्त्वं लभ्यते। ऋग्वेदे मानवेतरजीवाः यथा अस्माकं पंचतंत्रे अथवा हितोपदेशे यथा पशुपक्षिणां व्यवहारेण नीतिशिक्षा प्रदत्ता वर्तते, तद्वत् ऋग्वेदेपि मानवेतरजीवाः मानवानां प्रतिनिधिरूपेण चित्रिताः सन्ति। तत्र अहम् एकमेव उदाहरणं दातुम् इच्छामि। तत्र मण्डूकसूक्ते मण्डूकध्वनेः ब्राह्मणानां वेदपाठेन तुलना कृता वर्तते। मण्डूकः यदा मण्डूकस्य ध्वनिं श्रुत्वा यः मंत्रकर्ता ऋषि वर्तते अथवा मंत्रद्रष्टा यः ऋषिः वर्तते तो सः मण्डूकध्वनेः तुलनां ब्राह्मणानां वेदपाठेन कृतवान्। तथैव ऋग्वेदे एव सर्मापणिसंवादः यः वर्तते तत्र सर्मा नाम्नी काचित् या सुनी अस्ति सा उपदेशं ददाति। तत्रापि चातुर्यं वर्तते। उपदेशं दत्वा पणीन् सा बोधयति। पणयः
तां सुनीं शर्मा नाम्नीं सुनीं भगिनीरूपेण स्वीकुर्वन्ति। अतः एतत् प्रमाणितं भवति यत् तदानीमपि ऋग्वैदिककालेपि अस्माकं मानवानां सम्बन्धः पशुभिः साकम् आसीत्। एतत् अद्यैव जातम् इति नास्ति। एतेन अथ च न केवलं शुनकादिभिः पशुभिः सह अपितु जीवैः सह अन्यैः जीवैः सह अपि मानवानाम् आत्मीयव्यवहारः आसीत् तदानीम् इत्यपि वयं ज्ञातुं शक्नुमः एतद् दृष्ट्वा। एवम् अन्येऽपि केचन नीतिकथायाः सन्दर्भाः अस्माभिः लभ्यन्ते। यथा छान्दोग्योपनिषदि अस्माकं नीतिकथायाः बीजानि लभ्यन्ते। निरुक्ते अपि कश्चित् कथायाः बीजभूतः प्रसङ्गः अस्ति। महाभारते बहूनां तादृशकथानां प्रसङ्गाः सन्ति याभ्यः कथाभ्यः वयं शिक्षां प्राप्नुमः। एवमेव रामायणेऽपि तादृशाः प्रसङ्गाः लभ्यन्ते। नीतिमञ्जरी तु तादृशः ग्रन्थः एव वर्तते। पुनः पञ्चतन्त्रमस्ति, अनन्तरं हितोपदेशः वर्तते। अयम् अतीव संक्षेपः वर्तते वस्तुतः नीतिकथानाम् उद्भवविकासस्य। विस्तरः तु तादृशेषु आकरग्रन्थेषु द्रष्टव्यः। इदानीम् अस्माकं केवलम् एतदेव वक्तव्यमस्ति यत् वस्तुतः पञ्चतन्त्रग्रन्थः एव नीतिकथायाः सर्वप्रथमः स्वतन्त्रः ग्रन्थः अद्यत्वे लभ्यते। पंचतंत्रस्य प्रणेता विष्णुशर्मा नामकः कश्चन ब्राह्मणः वर्तते। सः पंचतंत्रस्य रचना अमरशक्तेः राज्ञः कश्चन अमरशक्ति नाम राजा आसीत्। तस्य मूर्खपुत्राणां शिक्षार्थं पंचतंत्रस्य रचना विष्णुशर्मणा कृता अभवत्। पंचतंत्रे वस्तुतः पंच मुख्य कथाः सन्ति। तत्र सिंहवृषभयोः कथा एका वर्तते। सिंहवृषभयोः मैत्री आसीत्। तत्र कश्चन आगत्य उभयोः मध्ये भेदम् उत्पादयति। एवमेव काककूर्मादीनाम् एका कथा वर्तते। पुनः काकोलूककथा तत्र वर्तते। पुनः वानरमकरयोः कथा वर्तते। अनन्तरं ब्राह्मणी नकुलयोः कथा वर्तते। एवमेव अयं ग्रन्थः पंचविभागेषु विभक्तः वर्तते। तत्र प्रथमः यः विभागः वर्तते तस्य नाम मित्रभेदः इति अस्ति। मित्रभेदः अर्थात् द्वयोः मित्रयोः मध्ये भेदः उत्पादितः। तदनन्तरं मित्रसम्प्राप्तिः माने कस्यचित् विशिष्टस्य मित्रस्य तत्र प्राप्तिः भवति। तदनन्तरं तृतीयः यः विभागः वर्तते तत्र काकोलूकीयम् इति नाम्ना तस्य व्यपदेशः कृतः अस्ति। तत्र कश्चन काकः अस्ति अथ च कश्चन उलूकः अस्ति। तयोः कथा माध्यमेन विशिष्टा एव काचित् नीतिशिक्षा प्रदत्ता वर्तते। अतः काकोलूकीयम् इति नाम तस्य वर्तते। पुनः चतुर्थः यः विभागः वर्तते सः लब्धप्रणास इति संज्ञकः अस्ति। लब्धप्रणास नाम्ना तस्य व्यपदेशः कृतः वर्तते। एवमेव अपरीक्षितकारकं यदस्ति तत् अतीव प्रसिद्धं वर्तते। अपरीक्षितकारकं यः विभागः वर्तते पंचतंत्रस्य सः पंचमः विभागः अस्ति। इदानीं पंचतंत्रस्य यः विभागः वर्तते मित्रभेदः, तस्य मित्रभेदस्य वर्णविषयः वर्तते द्वयोः मित्रयोः मध्ये भेदकल्पना। वस्तुतः यावत् मित्रयोः भेदः न भवति तावत् तयोः अन्यतमस्य कस्यापि यः कोऽपि हानिं कर्तुं न शक्नोति। अतः ये दुष्टाः भवन्ति ते आदौ किं कुर्वन्ति, मित्रयोः मध्ये भेदम् उत्पादयन्ति। अनन्तरं तेषु तयोः अन्यतमं कमपि प्रहरन्ति। तथैव अत्र आसीत् पिङ्गलक नाम कश्चन सिंहः आसीत्। सजीवक नाम कश्चन वृषभः अपि आसीत्। उभयोः मध्ये महती प्रीतिः आसीत्। उभयोः प्रीतिं दृष्ट्वा केचन नीचप्राणिनः ये भवन्ति ते अतीव दुःखम् अनुभवन्ति स्म। वस्तुतः अस्य वृषभस्य मांसेन अस्माकम् उदरपूर्तिः भवितुमर्हति इति केचन नीचप्राणिनः विचारयन्ति स्म। अतः ते करटक दमनक नामानौ यौ शृगालौ आस्तां तौ किं कृतवन्तौ,
उभयोः सिंहवृषभयोः मध्ये भेदम् उपस्थापितवन्तः। अनन्तरं सः यः सजीवकः अथवा सजीवक नाम यः वृषभः आसीत् सः वृषभः हतः अभवत्। एवं दुष्टाः ये भवन्ति ते कथं मित्राणां मध्ये अथवा मित्रयोः मध्ये भेदम् उत्पादयन्ति इति अत्र अतीव सरलया, अतीव सरसया अथ च अतीव महत्वपूर्णया भाषया वर्णितं वर्तते। एतद् भवद्भिः अवश्यमेव पठनीयम्। पुनः द्वितीयः मित्रसम्प्राप्तिः इति यः विभागः वर्तते तत्र काक, कच्छप, हिरण, मूषक प्रभृतीनां निर्बलप्राणिनां वर्णनं वर्तते। वस्तुतः साधनहीनाः सन्तोपि ते मैत्रीबलेन ससुखं जीवनं यापितवन्तः। तत्र ग्रन्थकारस्य अयमेव अभिप्रायः वर्तते यत् काकः किमपि नास्ति, कक्षपः किमपि नास्ति, हिरणः किमपि नास्ति, मूषकः किमपि नास्ति, पशुषु अपि एते सर्वे क्षुद्र प्राणिनः सन्ति, किन्तु एते सर्वे मिलित्वा कथं परस्परं जीवनं यापितवन्तः तेषां जीवनयापनेन अस्माभिः काचित् शिक्षा अवश्यमेव ग्राह्या। तदनन्तरं तत्र काकोलूकीय विभागे स्वार्थसिद्ध्यर्थं शत्रुना सह मैत्रीं कर्तुं शिक्षितः वर्तते। अनन्तरं किं स्वार्थसिद्धेः अनन्तरं तस्य विनाशोऽपि करणीयः इत्यपि तत्र शिक्षितम् अस्ति। अत्र कश्चन काकः अस्ति, सः किं करोति, उलूकेन सह मित्रतां प्रति करोति। मित्रतां कृत्वा अनन्तरं सः तस्य निवासस्थानमपि विनाशयति। काकः चतुरः आसीत्, उलूकेन तस्य किमपि भयमासीत्, अतः सः किं करोति, सः स्वस्वार्थसिद्ध्यर्थम् उलूकेन सह आदौ मैत्रीं करोति इति कथा तत्र काकोलूकीये चर्चिता अस्ति। लब्धप्रणासे बुद्धि यस्य बलं तस्य इति शिक्षितं वर्तते। यः बुद्धिमान् अस्ति, कायेन लघु सन्नपि यः बुद्धिमान् अस्ति सः कथं विजयं प्राप्नोति इति तत्र प्रतिपादितम् अस्ति। अत्र वानरमकरयोः मैत्री कथा अस्ति। मकरस्य पत्नी वानरस्य मधुरं हृदयं खादितुम् इच्छति। मकरः किं करोति, तदर्थं मकरः प्रयत्नं करोति, किन्तु वानरः एतदुक्त्वा ततः मुक्तः भवति यत् मम हृदयं वृक्षस्य कोटरे रक्षितमस्ति। वस्तुतः हृदयलोभात् मकरः वानरं नीत्वा स्वगृहं गच्छति। अनन्तरं तं स्वपृष्ठे आरोप्य यदा गृहं प्रापयितुं वानरं नीत्वा तटम् आगच्छन् आसीत्, तदानीं सः उक्तवान् यत् एवमस्ति यत् मम हृदयं तु तत्र तटे यः वृक्षः वर्तते तस्य कोटरे विद्यते इति कृत्वा पूर्वं कथं न उक्तः भवता, अहं तु तत्रैव त्यक्त्वा आगतोऽस्मि। एवं कृत्वा सः वानरः मकरात् आत्मरक्षणं करोति। एतादृशं प्रतिपादनं तत्र कृतं वर्तते। अपरीक्षितकारकं यदस्ति तद्वस्तुतः अतीव प्रसिद्धमस्ति। तत्र एवं शिक्षितमस्ति यत् अविचार्य किमपि न कर्तव्यं। विचारं विना, पूर्वविचारं विना, परामर्शं विना यः किमपि करोति तस्य विनाशः अवश्यं भावी। तत्र काचित् ब्राह्मणी आसीत्। स्वप्रियस्य पुत्रस्य च रक्षकं नकुलम् एतद्विचार्य हतवती यत् तस्याः पुत्रः तेनैव नकुलेन दष्टः। वस्तुतः सः नकुलः किमकरोत्, तस्य पुत्रं द्रष्टुं यः सर्पः आगतः आसीत् तस्य वधं कृतवान् आसीत्। तेन रक्तमुखः सः जातः आसीत्, किन्तु तं दृष्ट्वा ब्राह्मण्याः मनसि एवम् आगतं यत् अयं नकुलः मम पुत्रं हतवान् अस्ति। अविचार्यैव सा तं नकुलं हतवती। तेन तदनन्तरं तस्याः केवलं पश्चात्तापः एव समभवत्। एतादृशी कथा अपरीक्षितकारके प्रतिपादिता अस्ति। एवं पशुपक्षिणां व्यवहारवर्णनविषयेण पंचतंत्रे नीतिशिक्षा दत्ता वर्तते। अयं ग्रन्थः पंचमे ईस्वीय शतके खुसरो अनोशेरवा इत्याख्यस्य राज्ञः काले हकीम बुर्जोई नामकः कश्चन विद्वान् पंचतंत्रस्य पहलवी भाषायाम् अनुवादम् अकरोत्।
तदनन्तरम् अस्य ग्रन्थस्य अरबी प्रभृति भाषासु अनुवादाः समभवन्। तेन अस्य ग्रन्थस्य समग्रेपि भूमण्डले प्रचारः समभवत्। वस्तुतः अयं ग्रन्थः न केवलं भारते यथा यस्य प्रसिद्धिः वर्तते तदपेक्षया विदेशेषु अन्येषु देशेषु अस्य ग्रन्थस्य महती प्रसिद्धिः वर्तते। विश्वस्य सर्वासु भाषासु अस्य ग्रन्थस्य अनुवादः जातः। तम् अनुवादं पठित्वा विश्वस्य अन्यासु भाषासु तादृशसाहित्यस्य रचना अपि अभवत्। एवं कृत्वा पंचतन्त्रस्य न केवलम् अस्माकं भारते न केवलम् अस्माकं समाजे अपितु विश्वस्य सर्वेषु समाजेषु अतीव महत्त्वं वर्तते। अयं पंचतन्त्राख्यः एव ग्रन्थः यः वर्तते सः हितोपदेशस्य उपजीव्यभूतः ग्रन्थः वर्तते। अस्य हितोपदेशस्य यः प्रणेता आसीत् नारायणपण्डितः सः एतं पंचतन्त्राख्यं ग्रन्थमेव उपजीव्य हितोपदेशस्य रचनां कृतवान्। तस्यैव हितोपदेशस्य कश्चन भागविशेषः वर्तते मित्रलाभः, यः भवतां पाठ्यक्रमे वर्तते। नारायणपण्डितः हितोपदेशस्य आदौ स्वयं वदति यत् श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। यः हितोपदेशः ग्रन्थः अस्ति मम, तस्य ग्रन्थस्य अध्ययनेन संस्कृतोक्तिषु पाटवम् आयाति। अर्थात तत्र तथा सरला भाषा अस्ति, तथा सूक्तीनां प्राधान्यम् अस्ति यत् तस्य अध्ययनं कृत्वा तत् श्रुत्वा वा यः कोऽपि संस्कृतोक्तिषु पटुः भवितुम् अर्हति। अथ च तत्र ये विषयाः प्रतिपादिताः सन्ति ते विषयाः नीतिसम्बद्धाः वर्तन्ते, अस्माकं दैनन्दिनजीवनसम्बद्धाः वर्तन्ते। अतः तत्र जीवनस्य शिक्षां नीतीनां च शिक्षाम् अतीव सारल्येन प्राप्तुं शक्नोति यः कोऽपि। तदर्थं नीतिग्रन्थानाम् अध्ययनस्य आवश्यकता नास्ति, धर्मशास्त्रीयग्रन्थानाम् अध्ययनस्य, महाभारतादीनां वा ग्रन्थानाम् अध्ययनस्य आवश्यकता नास्ति। सः वदति यत् मम हितोपदेशग्रन्थम् अधीत्य यः कोऽपि नीतिविद्यां ज्ञातुं शक्नोति। यन्नवे भाजने लग्नः संस्कारो नान्यथा भवेत् कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। सः वदति यथा नवे भाजने नूतन भाजनस्य निर्माणं यदा मृत्तिकया करोति कुम्भकारः, तदा किं करोति, निर्माणानन्तरं तत्र कामपि रेखां ददाति अथवा कमपि रङ्गविशेषं ददाति, वर्णविशेषं वा ददाति। पाकानन्तरं सा रेखा तस्मिन् पात्रे आजीवनं भवति, तस्य विनाशः न भवति। तद्वत् कथाच्छलेन बालानां अर्थात ये इदानीं बालकाः सन्ति, ये अध्ययनार्थम् उद्यताः सन्ति, कथाच्छलेन बालानां इह नीतिः कथ्यते। इह माने अस्मिन् ग्रन्थे नीतिः कथ्यते अर्थात नीतिः उपदिश्यते। तो बालानाम् इति शब्देन बालाः कीदृशाः भवन्ति, बालाः भाजनवत् भवन्ति। यथा इदमिदानीं निर्मितं यद् भाजनं वर्तते तद्वद् बालानां मनः भवति। यः संस्कारः बाल्यकाले दीयते स संस्कारः आजीवनं तिष्ठति। अतः बालानां शिक्षार्थम् अयं ग्रन्थः तेन प्रणीतः वर्तते। सः हितोपदेशस्य विभागविषये अपि वदति। मित्रलाभः, सुहृद्भेदः, विग्रहः, सन्धिरेव च। अत्र चत्वारः भागाः सन्ति। एकः वर्तते मित्रलाभः, अपरः वर्तते सुहृद्भेदः, अनन्तरं वर्तते विग्रहः, तदनन्तरं वर्तते सन्धिः। एतेषां शीर्षकानुसारेणैव विषयाणां प्रतिपादनं वर्तते। यथा मित्रलाभे मित्रस्य प्राप्तिः, पुनः सुहृद्भेदे तत्र मित्रयोः मध्ये भेदस्य, पुनः विग्रहः, तथैव सन्धिः। एवं चतुर्षु शीर्षकेषु तादृशकथानाम् एव संकलनं वर्तते अथवा कथानां लेखनं तेन कृतं वर्तते। सः हितोपदेशकर्ता यः नारायणपण्डितः आसीत्, सः अस्य श्लोकस्य द्वितीयपङ्क्तौ वदति यत् अत्र पंचतन्त्रात् तथान्यस्मात् ग्रन्थादाकृष्य लिख्यते। एतत् यद् मया अत्र प्रतिपाद्यते तत् अप्रामाणिकं नास्ति।
कथम अप्रामाणिकं नास्ति? यतोहि मया स्वविचारेण स्वातंत्रेण अप्रामाणिकं किमपि न लिख्यते। यद् लिख्यते तत् पंचतंत्रात् आकृष्य अन्यस्मात् अर्थात महाभारत रामायण प्रभृति ये ग्रंथाः सन्ति तेभ्यः आकृष्य अत्र मया लिख्यते। अतः किमस्ति? यदि नाम ते ग्रंथाः प्रामाणिकाः सन्ति, तेषां ग्रंथानां विषयाः प्रामाणिकाः सन्ति, तर्हि यदि अहम् अत्र लिखामि तर्हि ममापि लेखनम् अत्र प्रामाणिकमेव भविष्यति। अतएव अहम् अत्र स्वातंत्र्यतया किमपि न लिखामि, अपि तु पंचतंत्रादयः ये अस्माकं नीति प्रतिपादकाः ग्रंथाः सन्ति तेभ्यः विषयान् आदाय अत्र प्रतिपादयामि। हितोपदेशस्य रचनायाः प्रयोजनं राज्ञः सुदर्शनस्य पुत्राणां कृते नीतिशिक्षा प्रदानमेव आसीत्। किमासीत्? कश्चन सुदर्शन नाम राजा आसीत्। सः राजा वस्तुतः तस्य पुत्राः ये आसन् ते पुत्राः अतीव मूर्खाः आसन्, अर्थात तेषां नीतिशिक्षा नासीत्, ते शास्त्राणाम् अध्ययनं न कृतवन्तः आसन् इति कृत्वा सः राजा अतीव दुःखितः आसीत्। तदनन्तरं सः पंडितसभायाम् आहूय उक्तवान् यत् मम पुत्राणां शिक्षां कः दास्यति? तदर्थं नारायणपण्डितः सज्जितः अभवत्। अनन्तरं सः तान् पुत्रान् स्वीकृत्य शिक्षाम् आरब्धवान्। तेन तस्य पुत्राः शिक्षिताः अभवन् इत्येव कथा अत्र वर्तते। हितोपदेशेपि यथा अहं पूर्वम् उक्तवान् अस्मि यत् चत्वारः भागाः सन्ति। तत्र मित्रलाभः अस्ति, सुहृद्भेदः अस्ति, विग्रहः अस्ति, सन्धिः वर्तते इति अहम् उक्तवान् एव अस्मि। तत्र मित्रलाभस्य या कथा वर्तते तस्य उपदेशं नारायणपण्डितः आदौ एव कृतवान् अस्ति। एकस्मिन् पद्ये एव तस्य निर्देशः वर्तते। सः वदति, असाधनाः वित्तहीनाः बुद्धिमन्तः सुहृत्तमाः साधयन्त्याशु कार्याणि काककूर्ममृगाखुवत्। असाधनाः अर्थात येषां किमपि साधनं नास्ति, वित्तहीनाः ये वित्तेन हीनाः भवन्ति, येषां सविधे धनं न भवति, किन्तु ये बुद्धिमन्तः भवन्ति अथ च सुहृत्तमाः भवन्ति, परस्परं येषां मैत्री भवति, ते कार्याणि आशु साधयन्ति। आशु अर्थात शीघ्रं कार्याणि साधयन्ति। यत्किमपि कठिनात् कठिनतरं कार्यं भवतु, ते सुहृत्तमाः ये बुद्धिमन्तः भवन्ति, ते भवन्तु नाम वित्तहीनाः, ते भवन्तु नाम साधनहीनाः, तथापि ते स्वकार्यं साधयन्त्येव। कथं साधयन्ति? तस्य उदाहरणं ददाति। काककूर्ममृगाखुवत्। काकः काकः एव, कूर्मः कच्छपः, मृगः हरिणः, आखुः मूषकः। एतेन काककूर्ममृगाखुवत् इति उक्त्वा, यथा एतेषु काककूर्ममृगाखुषु परस्परं मैत्री तु आसीत्, किन्तु एते असाधनाः आसन्, वित्तहीनाः आसन्, किन्तु बुद्धिमन्तः आसन्, सुहृत्तमाः आसन्। एते परस्परं मिलित्वा स्वकार्याणि सम्यक्तया साधितवन्तः। अतएव मित्रलाभे एतेषां कथा वर्णिता अस्ति। पुनः सुहृद्भेदस्य कथा या अस्ति, तत्र सः एकस्मिन् पद्ये तदपि निर्दिष्टवान् अस्ति नारायणपण्डितः। वर्धमानो महास्नेहो मृगेन्द्रवृषभयोर्वने पिशुनेनातिलुब्धेन जम्बुकेन विनाशितः। सुहृद्भेदः, सुहृदोः मध्ये यः भेदः कल्प्यते, तेषाम् अविश्वासः, तयोः मध्ये यः अविश्वासः उत्पाद्यते, तस्य कथा अत्र सुहृद्भेदे प्रतिपादिता अस्ति। कथं? सः वदति नारायणपण्डितः तस्य कथायाः बीजं, वर्धमानः महास्नेहः। महान् यः स्नेहः आसीत् मृगेन्द्रवृषभयोः, सिंहवृषभयोः, सः कीदृशः आसीत्? वर्धमानः आसीत्, वृद्धिं गच्छन् आसीत्। उभयोः मध्ये अतीव उत्कृष्टतमा मैत्री आसीत्। किन्तु तस्याः मैत्र्याः विनाशकः कः अभवत्? यः पिशुनः अतिलुब्धः जम्बुकः अर्थात् शृगालः आसीत्, तेन
तयोः मध्ये भेदम उत्पाद्य तयोः मैत्री विनाशिता। तादृशः यः जम्बूकः शृगालः आसीत् तेन तथा कार्यं कृतम्। अतः अस्माभिः तादृशैः जम्बूकैः सावधानेन भाग्यम् इत्येव अत्र तस्य वक्तव्यमस्ति ग्रन्थकारस्य। पुनः विग्रहस्य कथा, विग्रहाख्यः यः भागः वर्तते हितोपदेशस्य, तत्र हंसैः सह मयूराणां विग्रहे तुल्यविक्रमे विश्वास्य वंचिता हंसाः काकैः स्थित्वारि मंदिरे। अत्रापि तथैव नीचाः ये काकाः सन्ति ते काकाः कथं कथं कृतवन्तः इति प्रतिपादितम् अस्ति। तुल्य विक्रमे हंसैः सह मयूराणां विग्रहे तुल्य विक्रमे, तेषां विग्रहः जातः आसीत्, हंसैः सह मयूराणां विग्रहः जातः आसीत्। तत्र विश्वास्य हंसाः कैः वंचिताः, काकैः वंचिताः। तत्र ये काकाः आसन् ते विश्वासं कारयित्वा हंसान् वंचितवन्तः इति एषा कथा विग्रहकथायां विग्रहविभागे प्रतिपादिता वर्तते। अनन्तरं सन्धेः कथा। सन्धौ किमस्ति? वृत्ते महति संग्रामे राज्ञोर्निहित सेनयोः स्थेयाभ्यां वृद्धचक्राभ्यां वाचा संधि कृतः क्षणात् इति एषा कथा तत्र प्रतिपादिता अस्ति। वस्तुतः किमस्ति तत्र सन्धेः द्वयोः मध्ये कथं सन्धिः भवेत् इति प्रतिपादनं ग्रन्थकारेण अत्र कृतं वर्तते। अयमेव एतस्य वस्तुतः अत्र किमस्ति, अस्माकं यः पठनीयभागः वर्तते सः हितोपदेशान्तरवर्ती मित्रलाभः अस्माकं पठनीय विषयः वर्तते। मित्रलाभे परस्परम् अनुस्यूताः नवकथाः सन्ति। वस्तुतः प्रधानकथा तत्र एका एव, तया कथया सह अन्याः अपि कथाः प्रचलन्ति, अतः तत्र नवकथाः सन्ति। एतासां कथानां क्रमः एवं वर्तते। आदौ काककच्छप मृगादीनां कथा वर्तते, पुनः तत्रैव एका वृद्धव्याघ्रपथिकयोः कथा वर्तते, तदनन्तरं मृगकाकादीनां कथा तत्र अस्ति, पुनः गृध्रमार्जारयोः कथा वर्तते, पुनः मूषकपरिव्राजकयोः कथा वर्तते, पुनः वृद्धवणिजः कथा वर्तते, पुनः आखेटकसूकरादीनां कथा वर्तते, पुनः लावण्यवत्याः कथा वर्तते, तदनन्तरं शृगालहस्तिनोः कथा वर्तते। एवं नवकथाः तत्र सन्ति। वस्तुतः एताः याः कथाः सन्ति तत्र काककच्छपमृगादीनां कथाविषये अथवा वृद्धव्याघ्रपथिकयोः कथाविषये अहम् आगामिनि पाठे चर्चां करिष्यामि। तत्र कश्चन वृद्धव्याघ्रः आसीत्, सः अतीव श्रान्तः आसीत्, तस्य इदानीं शक्तिः आखेटार्थं तस्य शरीरे शक्तिः नासीत्, अतः कथं सः वञ्चयित्वा पथिकं कमपि भुक्तवान् इत्यपि तत्र लोभः न करणीयः इति एषा शिक्षा दत्ता वर्तते। एवमेव चित्रग्रीवादीनां कथाव्याजेन तत्र बह्व्यः कथाः प्रतिपादिताः सन्ति। इदानीम् अस्माभिः अस्य पाठस्य उपसंहारः क्रियते। तत्र आदौ भवन्तः पठितवन्तः सन्ति नीतिकथानाम् उद्भवः कथम् अभवत्, एतासां कथानां विकासः कथम् अभवत्। नीतिकथाः न केवलम् अद्य अस्माभिः पठ्यन्ते, एतासाम् अस्तित्वं केवलम् अद्यैव वर्तते इति नास्ति, अपितु वैदिकसाहित्ये, वेदेषु वैदिकसाहित्ये च एतासाम् अस्तित्वम् अस्माकं दृष्टिपथम् आयाति। छान्दोग्योपनिषदादौ तत्रापि सा कथा वर्णिता, तादृश्यः कथाः वर्णिताः सन्ति। एवं लोककथाः याः सन्ति तासामपि ज्ञानं भवन्तः प्राप्तवन्तः सन्ति। लोककथाः अद्यत्वे तादृश्यः अपि सन्ति यासां प्रचारः वस्तुतः साहित्यजगति नास्ति। अद्यापि लोककथाः बहव्यः सन्ति याः केवलं लोकानां मुखे राजन्ते, तासां लोककथानाम् अस्तित्वम् अद्यापि साहित्यजगति नास्ति। तादृश्यः कथाः अपि अस्माभिः अन्वेष्टव्याः। एवमेव अस्माभिः कथासाहित्यस्य उद्भवविषयेपि चर्चितं। तदनन्तरं पञ्चतन्त्रस्य परिचयः
अस्माभिः लब्धः। पंचतंत्रं यः ग्रंथः वर्तते सः वस्तुतः महान् ग्रंथः। तेन अस्माकं भारतीय संस्कृतेः महान् प्रचारः समभवत्। अयं पंचतंत्र ग्रंथः वस्तुतः पंचतंत्र नाम्ना प्रकाशितः वर्तते, किन्तु अस्य वस्तुतः किं नाम अस्ति इति अद्यापि अस्माभिः न ज्ञायते। तदर्थम् अस्माभिः ऐतिहासिकग्रन्थाः पठनीयाः सन्ति। अतीव प्राचीनतमः अयं ग्रन्थः वर्तते। अयं ग्रन्थः न सर्वप्रथमं पंचमशतके अनूदितः इत्यपि पहलवी भाषायां, यद्यपि सः अनूदित पहलवी भाषायाः अनुवादः अद्यत्वे न लभ्यते, किन्तु तादृशानुवादानां कारणादेव अयं पंचतन्त्रग्रन्थः विश्वस्य समस्तेषु देशेषु प्रचारम् अलभत्। पुनः पंचतन्त्रस्य विषयवस्तुविषयेपि वयं किञ्चित् चर्चां कृतवन्तः। अनन्तरं हितोपदेशस्य परिचयोऽपि अस्माभिः दृष्टः वर्तते। तस्य वैशिष्ट्यमपि अतीव संक्षेपेण दृष्टं वर्तते। इदानीम् अग्रिमव्याख्याने वयं हितोपदेशस्य कथां पठिष्यामः। काञ्चिदपि एकां कथाम् अथवा कथाद्वयम् आश्रित्य तत्र ज्ञानं प्राप्नुमः। तदनन्तरं वस्तुतः एतासां ग्रन्थानां यद् वैशिष्ट्यमस्ति तत् कथासु तु अस्त्येव, ततोप्यधिकं तस्य एतेषां ग्रन्थानां वैशिष्ट्यं सुभाषितेषु राजते। यानि सुभाषितानि एतेषु ग्रन्थेषु लभ्यन्ते तानि तु अवश्यं बहुमूल्यानि सन्ति, अस्माकं कृते मार्गदर्शकानि सन्ति, अस्माकं जीवनस्य कृते अतीव उपयोगीनि सन्ति। अतः वयम् एतेषां सुभाषितानां विषये किञ्चित् विशिष्य चर्चां करिष्यामः। एवं भवन्तः अत्र प्रथमपाठे यत् श्रुतवन्तः सन्ति तेन भवतां लाभः अवश्यम् अभवत् इति अहं चिन्तयामि। अतः पुनः भवतां कृते अहं शुभकामनाः वितीर्य धन्यवादं प्रदाय विरमामि।